इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचको निक्षितः शास्त्री। आदौ मुख्य वार्ताः। लोकसभायां ह्यस्तनं कार्यजातं विपक्षिदलानां कृषि अधिनियमान् अभिलक्ष्य कृतकोलाहल कारणात् स्थगितम्। राज्यसभायां ह्यः राष्ट्रपतेः अभिभाषणस्य धन्यवाद प्रस्तावम् अवलम्ब्य चर्चा समारब्धा। रक्षामन्त्री राजनाथ सिंहः एरो इण्डिया इत्याख्य प्रदर्शन्यां स्वदेशे निर्मितानां शस्त्राणां संवर्धमान आपूर्तेः उल्लेखं व्यदधात्। सर्वकारेण ट्वीटर इति सामाजिक संचार तन्त्रं कृषक विरोध प्रदर्शन सम्बन्धे दृढेन निर्दिष्टम्। अपि च चीन देशेन समुद्घोषितं यत् अयं विकासशील देशेभ्यः एककोटिमितं कोविड 19 प्रतिरोधि सूच्यौषधानि वैश्विक सूच्यौषध वितरण प्रकल्पस्य कोवैक्स इत्यनुसारं प्रदास्यति। प्रियाः श्रोतारः, कोरोणा महामारीं विरुध्य देशः ऐक्यभावनया युध्यते। भवन्तोऽपि अस्माभि सह सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखावरकं सन्धारयन्तु, सामाजिकदौर्यं परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। लोकसभायां ह्यस्तनं कार्यजातं विपक्षिदलानां कृषि अधिनियमान् अभिलक्ष्य कृतकोलाहल कारणात् स्थगितम्। विपक्षिदलसदस्यैः सर्वकारं विरुध्य उच्चैः कोलाहलं प्रारब्धम्। राज्यसभायां ह्यः राष्ट्रपतेः अभिभाषणस्य धन्यवाद प्रस्तावम् अवलम्ब्य चर्चा समारब्धा। एतदर्थं प्रश्नकालः स्थगितः। चर्चां सहभागितां कुर्वन्ति विपक्षिदलानि कृषकाणां विरोध प्रदर्शनमालक्ष्य कृषिसम्बद्धानां विधेयकानां निरस्तीकरणं याचितवन्ति। विपक्षिदलैः प्रोक्तं यत् कृषकान् विरुध्य संघर्षः नास्ति उचितः। विपक्षिदलस्य नेता गुलाम नबी आजादः अवोचत् यत् कृषि विधेयकानि संसदः स्थायि समितिं प्रति प्रेषयिष्यत् चेत् सुष्ठु समाधानं समागमिष्यत्। प्रधानमन्त्री नरेन्द्र मोदी अद्य गोरखपुर जनपदे चौरा चौरी घटनायाः शताब्दिकं समारोहं दृश्य श्रव्य संवाद प्रणालिकया 11 वादने उद्घाटयिष्यति। सममेव प्रधानमन्त्री डाकमुद्राम् अपि लोकेभ्यः समर्पयिष्यति। एकस्मिन् ट्वीट लेखे प्रधानमन्त्रिणा प्रोक्तं यत् चौरा चौरी घटना अस्माकं स्वाधीनता संघर्ष इतिहासे मुख्यं स्थानं भजते। एशियायाः बृहत्तमा एरो इण्डिया इत्याख्या प्रदर्शनी ह्यः रक्षामन्त्रिणा राजनाथ सिंहेन समुद्घाटिता। कार्यक्रमं सम्बोधयन् रक्षामन्त्री राजनाथ सिंहः स्वदेशे निर्मितानां शस्त्राणां संवर्धमान पूर्तेः उल्लेखं व्यदधात्। रक्षामन्त्रिणा सममेव देशे नागरिक उड्डयन क्षेत्रस्य विवर्धमानम् अभियाचनम् आलक्ष्य एतत् सम्बद्धानि संस्थानानि विशेषज्ञाः कार्यकर्तारश्च आमन्त्रितानि। तेनोक्तं यत् उद्योग जगतः सम्बद्धानां कार्याणां सुचारु संचालन विषये भारतं साम्प्रतं 63वां स्थानं भजते। सर्वकारेण ट्वीटर इति सामाजिक संचार तन्त्रं दृढेन निर्दिष्टं यत् सर्वकारस्य आदेशान् विहाय अनेन संचार माध्यमेन कृषक विरोधमभिलक्ष्य कृतानि विवादित ट्वीट लेखानि उद्घाटितानि। सूचना प्रविधि मन्त्रालयानुसारि ट्वीटर मञ्चे नैके जनाः भारत विरोधि लेखान् लिखन्तः सन्ति, यद्धि जनेषु अस्थिरताम् आनेतुं देशविरोधिनां दुष्प्रचार युक्तं दुष्प्रयत्नः। प्रशासनेन दृढेन उक्तं यत् ट्वीटर इति माध्यमः शब्द स्वातन्त्र्य नाम्ना देशविरोधि गतिविधीन् न चालयेत्। राष्ट्रपति रामनाथ कोविन्दः अद्य चतुर्दिवसात्मकीयायां कर्णाटक आन्ध्रप्रदेशयोः यात्रायां भविष्यति। राष्ट्रपतिः अद्य सायं बेंगलुरुनगरं प्रस्थास्यति, यत्र हि श्वः राष्ट्रपतिः एरो इण्डिया कार्यक्रमस्य समारोप कार्यक्रमं बेंगलुरुनगरे सम्बोधयिष्यति। चीन देशेन समुद्घोषितं यत् अयं विकासशील देशेभ्यः एककोटिमितं कोविड 19 प्रतिरोधि सूच्यौषधानि वैश्विक सूच्यौषध वितरण प्रकल्पस्य कोवैक्स इत्यनुसारं प्रदास्यति इति वार्ताः।